राहुकेतुकालसर्पदोषनिवारणाय श्रीकाळहस्तीश्वराय नमः। ॐ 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 राहुकेतुकालसर्पदोषनिवारणाय श्रीकाळहस्तीश्वराय नमः।